आरम्भं करोतु। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। अस्तु, सर्वेभ्यः सुप्रभातम्। वयं ह्यस्तनविषये अद्य किञ्चित् इतोपि अग्रे गच्छामः। अग्रे गत्वा इदानीं मम कल्पनानुसारं यदि भवति तर्हि अद्य वयम् अस्माकं ग्रन्थारम्भं कुर्मः। ततः पूर्वं यदवशिष्टं तत्र कृत्यप्रकरणविषये अहं प्रतिपादयामि। यथा पूर्वं वयं ह्यः यदा वयं ह्यः दृष्टवन्तः स्तरविषयस्य अनुवृत्तिः भवति। इदानीं ह्यः वयं दृष्टवन्तः यत् प्रत्ययविषये वयं ह्यः दृष्टवन्तः। यत् यत् प्रत्ययस्य किं भवति, क्षम्यतां किञ्चित् तत्र पाधातु विषये वयं ह्यः दृष्टवन्तः। तर्हि आकारान्तधातूनाम् एवं पट्टिका भवति, एवं गणः भवति। पाधातु, पाधातोः एवं पेय इत्यादि रूपाणि वयं ह्यः दृष्टवन्तः। तदनन्तरम् इकारान्ताः धातवः, इकारस्य गुणः भवति, भवन्तः जानन्ति, सार्वधातुकार्धधातुकयोः इति सूत्रं। तद् वयम् आरम्भतः वयं पश्यामः। जी धातु तत्र उदाहरणाय मया दर्शितम्। अत्र तत्र जे इति भवति, जेयम् इति भवति। तदनन्तरं पुनः अन्य तादृश इकारान्तधातवः जी यत् जेय, श्री यत् श्रेय, अनन्तरं क्षि यत् क्षेय इति, स्मि यत् स्मेय, श्वी यत् श्वेय इत्यादि। यथा पूर्वम् अहं सूचयामि, यत्र केवलं नपुंसकलिङ्गं रूपं दत्तमस्ति ते धातवः अकर्मकाः। अनन्तरं यत्र रूपत्रयं भवति पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्गेषु तत्र तत्र अस्माभिः अवगन्तव्यं यत् ते सकर्मकधातवः इति। ईकारान्ताः धातवः तेषामपि एवमेवं भवति। उदाहरणाय नी, क्री, डी, अनन्तरं भी, अनन्तरं शी इति धातवः। यत् नेय इति भवति, क्रेय, डेय, भेय इति प्रातिपदिकानि। एवं तत्र पार्श्वे रूपाणि अपि दत्तानि सन्ति। डेयं, भेयं, शेयम् इत्यादि रूपाणि दत्तानि सन्ति। उकारान्ताः धातवः, उकारस्य गुणः भवति, यदा ओकारः भवति ओकारस्य यकारादिप्रत्यये परे अवादेशः भवति। तत्र यकारादिप्रत्ययः भवति यदा तत्र किं भवति, परे अवादेशः भवति। वान्तोयि प्रत्यये इति तत्र नियमः अस्ति। समयानुसारं वयं पश्यामः। श्रु यत् इति अस्ति। उदाहरणाय श्रुधातु, श्रुधातोः यत् प्रत्ययः तत्र गुणः भवति श्रो इति भवति, गुणः भवति। तदनन्तरम् अवादेशः भवति, तर्हि श्रव इति भवति। यकारादिप्रत्यये परे तत्र अवादेशः अथवा आवादेशः भवति। तत्र श्रव य इति भवति, श्रव्य। तदनन्तरं पुनः तत्र त्रिषु लिङ्गेषु रूपाणि भवन्ति। श्रव्यः, श्रव्यौ, श्रव्याः, श्रव्या, श्रव्ये, श्रव्याः इति रूपाणि भवन्ति। तदनन्तरं तस्य कानिचन उदाहरणानि अत्र दत्तानि सन्ति। यदा श्रुधातोः यत् प्रत्यये तत्र श्रव्य इति भवति। दुधातोः यत् प्रत्यये दव्य, श्रु श्रव्य, सु सव्य, यु यव्य, अनन्तरं हु हव्य इति रूपाणि भवन्ति। तत्र श्रुधातु अस्ति, अकर्मकधातु अस्ति इति कृत्वा तत्र श्रव्यम् इति एकमेव रूपं तत्र अस्ति। तदनन्तरं पुनः यदि वयम् अग्रे गच्छामः तर्हि उकारान्तधातवः
अहम् इदानीं किञ्चित् शार्ट्कट् मध्ये वदामि। किमर्थम् इत्युक्ते इदानीं भवन्तः सामान्यतः तस्य स्वरूपं तु भवन्तः ज्ञातवन्तः। तेन कारणेन इदानीं बहुविवरणस्य आवश्यकता अस्ति इति अहं न पश्यामि। तर्हि तत्र पूयत्, पव्य, भव्य, अनन्तरं सव्य, अनन्तरं धव्य इत्यादि रूपाणि भवन्ति। पव्यः, पव्या, पव्यम् इत्यादि तत्र रूपाणि भवन्ति। एजन्तानां धातूनाम् एवं प्रवासः भवति। एजन्तानां धातूनाम् ए, ओ, ऐ इति एवमस्ति। तत्र आकारः आदेशः भवति, तदनन्तरं पुनः ईकारः भवति, तदनन्तरं पुनः एकारः भवति। एवं तत्र परिवर्तनानि भवन्ति। वयं विषयः कौमुद्यामस्ति, तदा वयं कथं केन सूत्रेण तत् कथं भवति इति वयं तस्मिन् काले पश्यामः। गै इति धातुः भवति, तत् आदौ गा भवति, तदनन्तरं गी भवति, तदनन्तरं गे इति भवति। म्लै इति धातुः म्ला इति भवति, म्लि इति भवति, अनन्तरं म्ले इति भवति। छो इति धातुः छ, अनन्तरं छि, अनन्तरं छे इति भवति। तर्हि तदनुसारम् एवं रूपाणि भवन्ति। पश्यतु, म्लै धातुः, म्लै धातोः म्ला इति तत्र आकारान्तत्वं प्रथमं भवति, तदनन्तरं प्रक्रिया पूर्णं प्रक्रिया भूत्वा म्लेय इति भवति। तन्मध्ये ये प्रत्ययाः प्रक्रियाः भवन्ति तद् यथा समयं कौमुद्यां पश्यामः। दोयत् देय, गैयत् गेय, ध्यैयत् ध्येय, तस्य तत्र रूपाणि दत्तानि सन्ति। गेयः, गेयः, गे इत्यादि रूपाणि दत्तानि सन्ति। पवर्गान्ताः अदुबधाश्च धातवः भवन्ति। केचन पवर्गाः धातवः, अन्यथा पुनः अदुबधाः धातवः। एतेषां कश्चन विशेषनियमः अस्ति। तदा लघुधातु लभ्य, रमधातु रम्य, तदनन्तरं पुनः गमधातु गम्य, शपधातु शप्य, जपधातु जप्य। तर्हि तदनुसारं तत्र रूपाणि लभ्यः लभ्या लभ्यं, रम्यः रम्या रम्यं, गम्यः गम्या गम्यं, शप्यः शप्या शप्यं, जप्यः इति रूपाणि भवन्ति। एवमेवम् अन्ये प्रत्ययाः अपि सन्ति। यथा उदाहरणाय ण्यप्रत्ययः इति एकः प्रत्ययः, कृत्यप्रत्ययः, ण्य इति कृत्यप्रत्ययः। तदनन्तरं पुनः पश्यतु, तत्र प्रायः ऋकारान्तेभ्यः धातुभ्यः भवति। ण्यप्रत्ययः सामान्यतः ऋकारान्तेभ्यः ऋहलोर्ण्यत् इति वयम् अग्रे पठामः। ऋकारान्तेभ्यः धातुभ्यः भवति, हलन्तेभ्यः धातुभ्यः भवति। अयम् आर्धधातुकप्रत्ययः, किञ्च णित् अस्ति, अत्र णकारः इत् भवति, णित् अस्ति। णित् प्रत्यये परे धातोः अजन्तस्य अङ्कस्य वृद्धिः भवति। तत्र उपधायाः यानि गुणादिकार्याणि उच्यन्ते तानि सर्वाणि भवन्ति। एतत् सर्वम् अस्माभिः उक्तं। यदा णकार णित् प्रत्ययः परे अस्ति चेत् अजन्तस्य अङ्कस्य वृद्धिः भवति इति नियमः, तत् पश्यामः। ण्यत् प्रत्ययस्य इडागमस्तु न भवति। ण्यत् प्रत्ययस्य नकारस्य तकारस्य च इत्संज्ञा भवति। प्रयोगे य इत्येव श्रूयते। यदा यत् इति अस्ति, ण्य इति अस्ति, अन्ततो गत्वा अनुबन्धलोपानन्तरं य इत्येव तत्र श्रूयेत। तर्हि ण्यप्रत्ययान्तस्य त्रिषु लिङ्गेषु तत्र रूपाणि भवन्ति। यदा एकम् उदाहरणं दर्शयामि। यदा कृ धातोः ण्यत् प्रत्ययः भवति। ण्यत् प्रत्ययः भवति चेत् तत्र वृद्धिः भवति। कृ आर् इति वृद्धिः भवति। कृ आर् इति वृद्धिः भवति। अनन्तरं तत्र य इति भवति, तथा कार्य इति भवति। पुल्लिङ्गे तत्र कार्यः, कार्यौ कार्याः इति सिद्धरूपं। स्त्रीलिङ्गे कार्या कार्ये कार्याः इति, नपुंसकलिङ्गे कार्यं कार्ये कार्याणि इति रूपाणि भवन्ति। अन्ये ऋकारान्तधातवः तत्र दत्ताः सन्ति। कृ धातु, स्मृ धातु, धृ धातु, भृ धातु, एते ऋकारान्तधातवः। रूपाणि तु कथं भवन्ति इति पश्यतु। तत्र कार्य इति प्रातिपदिकं, स्मार्य इति प्रातिपदिकं, धार्य इति प्रातिपदिकं, भार्य इति प्रातिपदिकं भवति। एवं ऋकारान्तधातवः तृ ण्यत्, पृ ण्यत्, कृ ण्यत्, गृ ण्यत् इत्यादयः रूपाणि पश्यन्तु। तत्र तार्यः इत्यादि रूपाणि भवन्ति। तत्र हलन्तेभ्यः धातुभ्यः णत् भवति। तर्हि एवं उपधास्थस्य अकारस्य वृद्धिः भवति। यत्र उपधा इति भवन्तः जानन्ति।
यदा अन्तिमवर्णात् पूर्ववर्णः तर्हि पठ इति धातु भवति तस्मात् ण्यत् प्रत्ययः तर्हि पाठ्य इति भवति तदनन्तरं पच धातोः ण्यत् प्रत्ययः भवति चेत् पाक्य इति भवति चकारस्य कुत्वं भवति भवन्तः जानन्ति दह धातोः ण्यत् भवति चेत् दाह्य इति भवति यज धातोः ण्यत् भवति चेत् याज्य इति भवति हलन्तेभ्यः धातुभ्यः ण्यत् इत्यस्य इकारस्य गुणः भवति यदा लिख धातु उपधा इकारः तस्य गुणः भवति लेख्य सिव धातु ण्यत् भवति चेत् सेव्य लिह धातु तत्र ण्यत् भवति लेह्य मिह धातु ण्यत् भवति चेत् मेह्य एवं तत्र अनुबन्धरूपेण तत्र रूपाणि दत्तानि सन्ति अहं किञ्चित् वेगेन अग्रे गच्छामि समानः विषयः केवलं प्रत्ययपरिचयाय एतत् दर्शयामि एवमेवम् उकारस्य अपि एवं भवति उकारस्य गुणः भवति उकारस्य गुणः भवति चेत् भू इत्यत्र भो इति भवति बोध्य भोग्य भुज धातु उत्तम भोग्य ऋच धातु अर्च्य अर इति गुणः भवति चेत् ऋकारस्य स्थाने अर इति भवति ऋकारस्य स्थाने अर इति भवति चेत् अर्च्य इति रूपं भवति प्रातिपदिकं भवति वृत इत्यस्य वर्त्य इति प्रातिपदिकं भवति एवं अपरः कश्चन प्रत्ययः अस्ति क्यप् प्रत्ययः इति तत्रापि एवं पश्यतु ण्यत् प्रत्ययः यत् प्रत्ययः ण्य प्रत्ययः एतेषां सर्वेषामपि अनुबन्धलोपानन्तरं य इत्येव अवशिष्येत परन्तु एतस्य अनुबन्धानां विशेषप्रयोजनमस्ति यदा णित् भवति णित् अस्ति इति कृत्वा तत्र वृद्धिः भवति णित् इति एकं निमित्तं किमर्थं निमित्तं वृद्धिनिमित्तम् अस्ति तत्र णित् अस्ति यदा क्यप् अस्ति अत्र क्यप् अस्ति चेत् पकारः इत् भवति ककारः इत् भवति पकारः इत् भवति इति कारणेन पित् भवति चेत् कानिचन कार्याणि भवन्ति ककारः इत् भवति चेत् कित् भवति चेत् वयं जानीमः तत्र गुणादिकार्याणि न भवन्ति कारणं वयम् आदौ दृष्टवन्तः यदि कित् प्रत्ययः भवति कित् प्रत्ययः भवति तर्हि गुणवृद्धिकार्याणि न भवन्ति इति वयं ज्ञातवन्तः तर्हि तदर्थं वस्तुतः अनुबन्धानां तत्र प्रयोगः अस्ति तर्हि सूत्रोक्तेभ्यः धातुभ्यः एव अयं प्रत्ययः भवति न तु सर्वेभ्यः धातुभ्यः क्यप् प्रत्ययस्य वैशिष्ट्यं नाम एषः प्रत्ययः सर्वेभ्यः धातुभ्यः न भवति यदा तव्यप्रत्ययः तव्यत् अनीयर इत्यादि प्रत्ययाः यदा वयं दृष्टवन्तः सर्वेभ्यः धातुभ्यः भवति परन्तु क्यप् प्रत्ययः वा ण्यत् प्रत्ययः वा भवतु ते विशिष्टधातुभ्यः भवति तत्र धातोः लक्षणमस्ति तादृशलक्षणयुक्तधातुभ्यः क्यप् प्रत्ययः भवति क्यप् इति कित् प्रत्ययः वर्तते तेन कारणेन यद्यपि अयम् आर्धधातुकः भवति चेत् किं भवति आर्धधातुकप्रत्ययः भवति चेत् तत्र गुणादिकार्याणि भवितुमर्हति सार्वधातुक अर्थधातुकयोः इति नियमः तदनुसारं तत्र गुणवृद्ध्यादिकार्याणि भवितुमर्हति परन्तु यदि प्रत्ययः कित् अस्ति चेत् अहम् उक्तवान् किङ् इति च इति तत्र निषेधः अस्ति तत्र किं भवति गुणादिकार्याणि न भवन्ति क्यप् प्रत्ययः यदि ह्रस्वात् परः अस्ति तर्हि ह्रस्वस्य तुक् इति एकः आगमः भवति ह्रस्वस्य पीति कृति तुक् इति एकं सूत्रं तत् सूत्रं पठामः वयं तत्र पित्त पकारः इत् भवति चेत् अनन्तरं कृत् प्रत्ययः भवति चेत् तुक् इति आगमः भवति एवं तत्र नियमाः क्यप् प्रत्यये ककारस्य पकारस्य च इत्संज्ञा भवति यकारः एव अवशिष्यते क्यप् प्रत्ययान्तस्य त्रिषु रूपेषु रूपाणि भवन्ति इति क्यप् प्रत्ययस्य सामान्यस्वरूपं तस्य एवमेवं रूपाणि भवन्ति भवन्तः पश्यतु तत्र स्तु धातोः क्यप् प्रत्ययः पश्यतु तत्र वैशिष्ट्यं नाम तस्य वैशिष्ट्यं नाम स्तु धातोः अनन्तरं क्यप् प्रत्यययोः मध्ये तुक् इति आगमः भवति तुक् इति आगमः भवति अत्र तस्य अनुबन्धलोपे केवलं तकारः अवशिष्यते चेत् स्तु त य इति दृश्यते स्तु त य एषः त इति तुकागमः तर्हि स्तुत्य इति रूपं भवति तत्र
पश्यतु तत्र स्तुत्याः त्रिषु लिङ्गेषु रूपाणि भवन्ति, त्रिषु लिङ्गेषु रूपाणि भवन्ति। तत्र कानिचन उदाहरणानि पश्यतु। तत्र यदा इ इति अस्ति तत्र इत्य इति रूपं भवति। अनन्तरं स्तु धातु स्तुत्य इति भवति। शासधातु तत्र ह्रस्वः नास्ति, तत्र शा इति दीर्घः अस्ति, तर्हि तत्र शासधातु अस्ति। तेन कारणेन तत्र किं भवति, तत्र केप् प्रत्ययः, तत्र तुकागमः नास्ति। शिष्य इति धातु इति प्रातिपदिकं। तत्र पुनः वृ केप् वृत्य, दृ केप् धृत्य, जुष केप्य जुष्य इति भवति। जुष्य इति भवति। अहं पश्यामि इदानीम् एतावन्तः प्रत्ययाः सामान्यतः कस्य प्रत्ययाः भवन्ति, एतस्य प्रत्ययाः भवन्ति, कस्य कृत्यप्रत्ययाः भवन्ति इति। अन्ये ये प्रत्ययाः सन्ति तदनन्तरम् इदानीं पूर्वकृदन्तस्य केचन भिन्नप्रत्ययाः भवन्ति, उत्तरकृदन्तस्य केचन प्रत्ययाः भवन्ति। तेषां प्रत्ययानां तु यथानुगुणं, यदा कृत्यप्रत्ययस्य वयं कौमुद्यां समाप्त्यनन्तरं वयं तत्र गच्छामः, तत्र गत्वा वयं पश्यामः इति कृत्वा अहम् इदानीम् अस्मिन् सन्दर्भे भवतां सर्वेषां हस्ते तत्र गणे एक PDF स्थापितवान् आसम्, वैयाकरणसिद्धान्तकौमुद्याः। केषां यदि भवतां हस्ते पुस्तकम् अस्ति तर्हि भवन्तः तत् पुस्तकं स्वीकुर्वन्तु, यदि टेक्स्ट् अस्ति चेत्। अन्यथा भवतां यदि सॉफ्ट कॉपी अस्ति कुत्रचित् तत्र भवन्तः तत् स्वीकुर्वन्तु। इतः वयम् इदानीं तस्य आरम्भं कुर्मः। साक्षात् सिद्धान्तकौमुद्याः वयम् आरम्भं कुर्मः। सिद्धान्तकौमुदी आरम्भकाले मम भवतां पुरतः द्वित्राः सूचनाः सन्ति। किञ्चित् पेशेन्स् स्थापनीयं भवति, कारणम् अत्र पूर्णं शास्त्रं। कदाचित् एकवारं श्रुत्वा अवगन्तुं शक्यते वा इति तथा नास्ति। तेन कारणेन किञ्चित् पेशेन्स् स्थापयित्वा द्वित्रिदिनानि तद् पूर्णरूपेण श्रवणीयानि। कारणं यदा वयं ज्वरनिर्गमनाय यदा ज्वरः भवति, ज्वरपरिहाराय औषधानि वयं स्वीकुर्मः। औषधानि सामान्यतः तिक्तानि भवन्ति। औषधं तिक्तमिति कृत्वा ज्वरः भवतु इति वयं न चिन्तयामः। एवमेव व्याकरणशास्त्रं किञ्चित् पठितुं कष्टमस्ति इति कृत्वा अहं व्याकरणमेव न पठामि इति न करणीयमस्ति। यदा आरम्भदिनेषु किञ्चित् कष्टं भवति कदाचित्, परन्तु यावत् शक्यम् अहम् अत्यन्तं सरलया रीत्या वदामि। यदि कष्टम् इति तथा न चिन्तनीयं। भवन्तः एकं करोतु, भवतां हस्ते एक नोट्बुक् स्थापयतु, अनन्तरम् एक लेखनस्य किमपि उपकरणं यत्किमपि अस्ति। कारणम् इदानीं लेखनोपकरणानि भिन्नानि जातानि कालस्य वैशिष्ट्यं तदस्ति। यदा केचन कंप्यूटर् मध्ये लिखन्ति, केचन पुस्तके लिखन्ति, केचन मोबैल् फोन् मध्ये लिखन्ति। यत्किमपि डिवैस् अस्ति भवतां पुरतः तद् लेखन उपयोगं करोतु, तादृशं स्थापयतु। अनन्तरं तद् भवन्तः टेक्स्ट् किञ्चित् पश्यन्तु इति तत्र मम एवमस्ति। कृतन्ते कृत्यप्रकरणम् इति विषयः। कृतन्ते कृत्यप्रकरणम् अहम् इदानीं मम पाठनस्य टेक्निक्स् अहं वदामि भवतां पुरतः। मम हस्ते एतादृशम् एक अहं स्क्रीन् शेर् करिष्यामि। तद् मम सौकर्यानुसारं मम स्क्रीन् शेर् भवति। तेन कारणेन भवतां एवं मम हस्ते द्वित्रि निमेषः अहम् एतत् प्रथमं समापयामि। मम हस्ते पुस्तकमस्ति। तत्र पुस्तकद्वारा अहं कारयामि। तत्र अनन्तरम् एकनिमेषः, मम हस्ते एक PDF अस्ति, निमिषद्वये तत् यदा मम सौकर्यानुसारम् अहं PDF द्वारा अपि दर्शयामि। अन्यथा अहं मम हस्ते एतद् भवन्तः द्रष्टुं शक्नुवन्ति। मम स्क्रीन् द्रष्टुं शक्नुवन्ति न? आम् आम् आम्। एतद् अष्टाध्यायी.com इति अस्ति। एतस्मादपि अहं प्रतिपादयामि। भवन्तः यदा अहं भवतां सॉफ्ट कॉपी अस्ति चेत् तत्र पुरतः एतदस्ति, किमस्ति तत्र
उपरि सिद्धान्तकौमुदी अस्ति, अधः बालमनोरमा अस्ति। अत्र तु अहं किञ्चित् भिन्नरीत्या भवन्तं वदामि। अत्र मनोरमा कौमुदी अस्ति, अहम् इतः दर्शयामि कृदन्तप्रत्ययप्रकरणमिति। अत्र दीर्घं विवरणमस्ति, परन्तु यद् आवश्यकं तदेव करिष्यामि। द्वितीयं तु यत्र मया प्रक्रिया करणीया अस्ति तत्र प्रक्रियाम् अहम् आरम्भदिनेषु अहं प्रक्रियां दर्शयितुं प्रयत्नं करिष्यामि। यदा यदा ब्लैक बोर्ड उपयुज्य यदा अहं करिष्यामि यदा तथा प्रयत्नं करिष्यामि दर्शयितुं तथा मम टेक्निक् भवति, इतः पाठनस्य सम्प्रदायः भवति। तर्हि आरम्भदिनेषु करिष्यामि, कारणं पुनः तस्य आवश्यकता नास्ति। कारणम् एकवारं भवन्तः तद् प्रक्रियाविषये जानन्ति, तदनन्तरम् अहं मौखिकं वदामि चेदपि भवन्तः अवगन्तुं शक्नुवन्ति। तर्हि अस्मिन् प्रकरणे इदानीं वयम् आरम्भं कुर्मः। भवन्तः पश्यन्तु तत्र पुस्तके भवतां तत्र प्रथमं सूत्रम् अस्ति, धातोः इति प्रथमं सूत्रमस्ति। तत्र धातोः इति सूत्रमस्ति तृतीयाध्यायस्य प्रथमपादस्य तत्र 91तमं सूत्रम्। 91तमं सूत्रमस्ति धातोः इति। भवन्तः जानन्ति तत्र भिन्न भिन्न प्रकारस्य सूत्राणि सन्ति। एतत् सर्वम् आरम्भकाले भवन्तः पठितवन्तः स्युः। संज्ञा अस्ति, परिभाषा अस्ति, विधि अस्ति, नियमसूत्रमस्ति, तत्र अधिकारसूत्रमस्ति, तत्र पुनः अतिदेशसूत्रमस्ति, इत्यादि सूत्राणि भवन्ति। अपवादसूत्राणि अपि भवन्ति। अतिदेशो अधिकारश्च षड्विधं सूत्रलक्षणमिति अस्ति। यदा किमस्ति तत्र संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशो अधिकारश्च षड्विधं सूत्रलक्षणम् इति अस्ति। षट् प्रकारकाणि सूत्राणि सन्ति। यदा तत्र अत्र धातोः इति सूत्रम् अधिकारसूत्रम् अस्ति। अधिकारसूत्रं नाम एतस्माद् आरभ्य इदानीम् आतृतीय समाप्तेः अधिकारः अयम् इति अस्ति। एतस्य अर्थः आतृतीय समाप्तेः अधिकारः इति। अर्थात् एकपदं सूत्रमस्ति। तत्र धातोः इति शब्दः पञ्चमी एकवचनम् अस्ति, पञ्चम्यन्तं पदमस्ति। अर्थात् धातोः इत्युक्ते यः धातुः भवति तस्मात् इत्यर्थः। एतत् सूत्रम् इदानीं तृतीय अध्यायस्य प्रथमपादस्य 91 इति सूत्रम्। तर्हि एतस्य अध्यायस्य अन्तिमपर्यन्तम् अर्थात् तृतीयाध्यायस्य समाप्तिपर्यन्तं तत्र एवमस्ति। एतस्य सूत्रस्य अधिकारः भवति। तस्मादेव अत्र लिखितमस्ति, अस्मात् सूत्रात् आरभ्य तृतीय अध्यायस्य समाप्तिपर्यन्तं किं भवति तत्र एकं सूत्रमस्ति, छन्दस्युभयथा इति सूत्रम्। छन्दस्युभयथा इति सूत्रमस्ति अष्टाध्यायी ग्रन्थस्य तृतीयाध्यायस्य अन्तिमं सूत्रम्। अर्थात् एकस्मिन् अध्याये पादचतुष्टयम्। इदानीम् एतत् तृतीयाध्यायस्य प्रथमपादः 91। इतः आरभ्य अष्टाध्यायी ग्रन्थस्य तृतीयाध्यायस्य अन्तिमसूत्रपर्यन्तम् इत्युक्ते चतुर्थे पादे अन्तिमसूत्रपर्यन्तं तद् द्योतयितुम् आचार्यः उक्तवान् आतृतीय इति प्रयोगः कृतः। अर्थात् आतृतीय समाप्तेः इति अभिव्यापकम् अस्ति। तत्र आतृतीय समाप्तेः इत्युक्ते तृतीयाध्यायस्य अन्तिमसूत्रमपि स्वीकृत्य तावत्पर्यन्तं तदपि अन्तर्भवति इति। तावत्पर्यन्तं किं भवति, धातोः इति अधिकारः। धातोः इति अधिकारः धातोः इति अधिकारः इत्युक्ते किमस्ति, अर्थात् ये प्रत्ययाः इदानीम् अग्रे विधीयन्ते, यदा वयं जानीमः तव्य प्रत्ययः वा भवतु, तव्य प्रत्ययः वा भवतु, क्यप् वा भवतु, ण्यप् वा भवतु, अस्मिन् प्रकरणे पूर्णकृदन्त प्रत्ययाः भवन्ति। कृत् प्रत्ययाः सर्वे अस्मिन् प्रकरणे भवन्ति। अर्थात् चतुर्थाध्यायस्य अन्तिमपर्यन्तं सर्वे प्रत्ययाः भवन्ति। तर्हि ते सर्वे प्रत्ययाः धातोः भवन्ति। पश्यतु, प्रत्ययाः कुतश्चित् भवन्ति। यदा एकदा प्रातिपदिकात् भवति, अन्यथा धातोः भवति।
यदा नाम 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 नाम्नः यत्र विषयः भवति, नामरूपाणि भवन्ति, यदा सु औजस् अम् औषस् इत्यादिकं वयं पश्यामः, अथवा स्त्री प्रत्ययान् वयं पश्यामः। स्त्री प्रत्ययाः भवति, तत्र टाप् डाप् चाप् इत्यादि स्त्री प्रत्ययाः भवन्ति, अथवा तद्धित प्रत्ययाः भवन्ति। एते सर्वे प्रत्ययाः प्रातिपदिकेभ्यः भवति, प्रातिपदिकात् भवति। तत्र ज्ञाप् प्रातिपदिकादिति अधिकारः भवति, प्रातिपदिकादिति अधिकारः भवति। परन्तु केचन प्रत्ययाः कुतः भवन्ति? धातोः भवन्ति, धातोः भवन्ति, धातु इति भवति। धातुलक्षणं वयं पूर्वं दृष्टवन्तः, भुवादयः धातवः इति। धातुः नाम किम् इति प्रश्नः। यदि धातुः नाम किं भवति? धातुः नाम भुवादयः धातवः इति। अर्थात् भूप्रभृतयः वासदृशाः। यथा क्रिया भुवादिगणपठितत्वे सति क्रियावाचकत्वं धातुत्वम् इति वयं जानीमः। भुवादिगणे पठिताः क्रियावाचकाः धातवः इति। भुवादिगणपठिताः इत्युक्ते पाणिनिना आचार्येण निर्दिष्टानि तत्र निर्दिष्टाः तत्र धातवः भवन्ति गणपाठे, सूत्र धातुपाठे। तत्र निर्दिष्टाः शब्दाः, तत्र निर्दिष्टाः ये शब्दाः क्रियावाचकाः ते धातवः इत्युच्यन्ते। तत्सर्वं वयम् अस्माकं प्रथमदिनस्य वर्गे वयं दृष्टवन्तः। औपदेशिकाः धातवः, अनन्तरं पुनः अन्ये सनाद्यन्ताः धातवः इति वयं दृष्टवन्तः। तर्हि अत्र धातु इति धातोः इति तत्र उक्तं। तर्हि अग्रे ये प्रत्ययाः भवन्ति कियत्पर्यन्तं? तृतीयाध्यायस्य समाप्तिपर्यन्तं ये प्रत्ययाः भवन्ति, अस्मात् सूत्रादारभ्य तृतीयाध्यायस्य किं भवति समाप्तिपर्यन्तं ये प्रत्ययाः वक्ष्यन्ते ते धातोः भवेयुः। धातोः इति पञ्चमी, धातोः भवेयुः इति। अर्थात् तृतीयाध्यायस्य द्वितीयः धात्वधिकारः अस्मात् सूत्रात् आरभ्यते। तत्र इतः पूर्वमपि एकः धात्वधिकारः भवति, तद् अन्तिमसूत्रपर्यन्तं पूर्वसूत्रपर्यन्तं तत् समाप्तम्। अत्र द्वितीयः धात्वधिकारः अस्ति तृतीय अध्याये। तदनन्तरं पुनः तत्र अस्ति, एतेषु सर्वेषु सूत्रेषु पठिताः प्रत्ययाः धातुभ्यः एव भवन्ति, प्रातिपदिकेभ्यः न इति अस्य अधिकारस्य आशयः इति दत्तमस्ति। पश्यतु, अस्य व्याप्तिः कियत्पर्यन्तं भवति? अस्मात् सूत्रात् आरभ्य तृतीय अध्यायस्य अन्तिमसूत्रपर्यन्तम् अस्ति। एतेषु सर्वेषु सूत्रेषु पठिताः तत्र प्रत्ययाः धातुभ्यः एव भवन्ति, प्रातिपदिकेभ्यः न भवति इति अस्य अधिकारस्य आशयः। तत्र अहम् उक्तवान्, भवतां पुरतः तद् सूचितवान्। तत्र अस्मिन् प्रकरणे अन्तिमं सूत्रम् अस्ति छन्दसि उभयथा इति। अत्र आचार्यः एतस्य टेक्निक् किञ्चित् यूस् कृतवान् अस्ति। तत् कथम् अस्ति इत्युक्ते, अत्र सामान्यतः लौकिकप्रयोगाणाम् अधिकतया तत्र विवरणं भवति। यत्र स्वरसम्बन्धी सूत्राणि भवन्ति, अर्थात् वैदिक स्वरसम्बन्धी सूत्राणि भवन्ति अस्मिन् प्रकरणे, तानि सूत्राणि आचार्यः अत्र न प्रतिपादयति। तदर्थं वैदिक स्वरप्रक्रिया इति सिद्धान्तकौमुद्यां कश्चन अन्यः भागः अस्ति, स्वरप्रक्रिया इति। तत्र आचार्यः तेषां सूत्राणां विवरणं करोति। अन्यथा क्रमशः सूत्राणि गच्छन्ति। यदि मध्ये मध्ये सूत्रसङ्ख्यां वयं पश्यामः, कदाचित् सूत्राणि न दृष्टानि भवन्ति। तर्हि तस्य आशयः भवति, एकं तु तद् अत्र सन्दर्भेण सह सम्बन्धितानि सूत्राणि न सन्ति, अन्यथा तत्र वैदिकस्वरविषयः भवति। तेन वैदिकस्वरविषयाः यत्र भवन्ति ते विषयाः स्वरप्रक्रियायामस्ति, तदत्र उल्लिखिताः न भवन्ति। अनन्तरं तदपि अहं वदामि, अपरमपि वदामि, यदा वयं क्रमशः पश्यामः, इदानीं 3191 इति सूत्रे वयं स्मः। यदा सर्वदा 391, 3191, 333 मध्ये एव वयम् इदानीं पूर्णम् अस्माकं प्रकरणं समाप्तिपर्यन्तं 3 मध्ये एव भवामः इति न। कुत्रचित् आनुषङ्गिकरूपेण यदा तत्र रूपसिद्धिनिमित्तम् अपेक्षितानि सूत्राणि अन्येभ्यः अध्यायेभ्यः अपि अत्र प्रतिपादितानि सन्ति।
यदा उदाहरणाय यदा वयं गच्छामः यदा करणीयम् इति करणीयं भवति यत्र यत्र यदा नकारस्य णत्वं भवति नकारस्य णत्वं न भवति तर्हि तानि सूत्राणि अष्टमाध्याये भवन्ति कानिचन सूत्राणि षष्ठे अध्याये भवन्ति तर्हि तानि सूत्राणि अपि आचार्यः अत्र आवश्यकतानुसारम् अत्र मध्ये मध्ये आचार्यः योजितवान् अस्ति तानि सूत्राणि तत्र तद् एकः महत्त्वपूर्णः विषयः अस्माभिः मध्ये तेन कारणेन वयं यदा वयं पश्यामः सूत्रम् एकैकं सूत्रं वयं पठित्वा गच्छामः तत्र तत्र अस्माभिः सूत्रसंख्या द्रष्टव्या भवति किमर्थम् इदं सूत्रं कस्मात् एतस्यैव प्रकरणस्य सूत्रं वा अथवा आनुषङ्गिकरूपेण अत्र आचार्येण आनीतं सूत्रं वा इति अस्माभिः द्रष्टव्यं भवति अहं वदामि तस्मिन् सन्दर्भे अहं वदामि एतद् आनुषङ्गिकं सूत्रमस्ति एतद् अत्र मुख्यं सूत्रमस्ति इति वयं पश्यामः तत्र चिन्ता न करणीया तर्हि अहं पश्यामि इदानीम् अत्र धातोः इति अधिकारः तत्र धातोः इति अधिकारे ये प्रत्ययाः अग्रे विधीयन्ते तव्य तव्य अनीयर इत्यादि सर्वेपि अत्र ये प्रत्ययाः विधीयन्ते ते सर्वे प्रत्ययाः ते सर्वे प्रत्ययाः कुतः भवति धातोः भवति अर्थात् धातु इति भवति तदेव अत्र विवरणं दत्तमस्ति अस्मात् सूत्रात् आरभ्य तृतीयाध्यायस्य समाप्तिपर्यन्तं ये प्रत्ययाः वक्ष्यन्ते ते धातोः भवेयुः तस्य विवरणमस्ति तृतीयाध्यायस्य द्वितीयः धात्वधिकारः अस्मात् सूत्रात् प्रारभते अस्य व्याप्तिः अस्मात् सूत्रात् आरभ्य तृतीयाध्यायस्य अन्तिमसूत्रपर्यन्तम् अस्ति एतेषु सर्वेषु सूत्रेषु पाठिताः प्रत्ययाः धातुभ्यः एव भवन्ति प्रातिपदिकेभ्यः न इति अस्य अधिकारस्य आशयः वयं जानीमः एतस्य अत्र अस्मिन् सन्दर्भे केचन अंशाः ज्ञातव्याः सन्ति तत्र पश्यतु तत्र अस्मिन् धात्वधिकारे तत्र किमस्ति कृत् प्रत्ययाः सन्ति इति उक्तम् तिङ् प्रत्ययाः तथा च तिङ् प्रत्ययानां स्थाने जायमानाः आदेशाः पाठिताः सन्ति यदा अस्मिन् अधिकारे यदा कृत् प्रत्ययाः इति अस्माभिः ज्ञातव्यमस्ति तत्र कृत् इति नाम कृत् इति संज्ञा अस्ति कृत् संज्ञा विधायकं सूत्रमस्ति कृत् अतिङ् इति सूत्रमस्ति तद् एकवारं स्मर्तव्यं तद् अस्मिन् प्रकरणे नास्ति तत् पूर्वम् आगतमस्ति तेन कारणेन अत्र दत्तमस्ति अहं तत् सूत्रं दर्शयामि भवते यदा किञ्चित् भवतां ज्ञानाय तत्र पश्यतु यदा इदानीं भवतः पुरतः भवतां स्क्रीन् मध्ये कृत् अतिङ् इति सूत्रं दृश्येत एतत् सूत्रम् अस्मिन् सन्दर्भे अस्माभिः ज्ञातव्यं कारणम् एतत् वस्तुतः तृतीयाध्यायस्य प्रथमपादस्य 93 तमं सूत्रमस्ति परन्तु भवतां पुस्तके तत् सूत्रं पूर्वमेव आगतमस्ति तिङ् प्रकरणे आगतमस्ति तेन कारणेन तद् अत्र वैयाकरणसिद्धान्तकौमुद्यां तत् सूत्रं न दृश्यते अत्र भवतां हस्ते यत् पुस्तकमस्ति तत्र 3191 अनन्तरं भवन्तः पश्यन्तु पुनः साक्षात् तत्र किं भवति 3191 अनन्तरं 3194 अस्ति तत्र सूत्रद्वयं तत्र न भवति कारणं सूत्रद्वयं पूर्वम् आगतमस्ति तेन कारणेन अत्र नास्ति इति तेन वयम् अत्र पश्यामः कृत् अतिङ् इति सूत्रमस्ति एतत् सूत्रम् अस्माभिः किञ्चित् द्रष्टव्यम् तत्र एवमस्ति कृत् अतिङ् इति द्विपदं सूत्रमेतत् एतत् सूत्रं भवन्तः नोट् कुर्वन्तु एतत् ज्ञातव्यं सूत्रं कृत् अनन्तरम् अतिङ् इति कृत् इति तत्र प्रथमा एकवचनम् अतिङ् इति प्रथमा एकवचनं तत्र इति अनुवर्तते तत्र उपपदं सप्तमीस्थम् इति एकं सूत्रमस्ति तस्मात् सूत्रात् तस्य अनुवृत्तिः भवति तत्र केचन अधिकाराः भवन्ति इदानीं त्यजतु अहं यदा समयानुसारं तत् सूचयामि संज्ञासूत्रम् अस्ति संज्ञासूत्रम् अस्ति एतद् संज्ञा विधीयते कृत् संज्ञा विधायकं सूत्रं कृत् संज्ञा विधायकं सूत्रमस्ति पश्यतु तत्र अस्मिन् धात्वधिकारे तिङ् वर्जितः प्रत्ययः कृत् संज्ञकः भवति इति अस्ति
सन्निहिते धात्वधिकारे तिङ् भिन्नः प्रत्ययः कृत्यसंज्ञः भवन्ति इति तत्र सिद्धान्तकौमुदी भवति। तत्र तिङ् भिन्नः प्रत्ययः कृत्संज्ञः भवति इति धात्वधिकारे। धात्वधिकारे विभागद्वयम्। धात्वधिकारे विभागद्वयम्। किं किं? धात्वधिकारे तिङ् प्रत्ययाः अपि भवन्ति, कृत् प्रत्ययाः अपि भवन्ति। तिङ् प्रत्ययाः इत्युक्ते वयं जानीमः भवति, भवतः, भवन्ति, भवसि, भवतः, भवता इत्यादिषु ये प्रत्ययाः तिप्तस्थि, सिप्तस्थ, मिप्वस्मस् इत्यादि 18 प्रत्ययाः तिङ् प्रत्ययाः। ते अपि धात्वधिकारे एव भवन्ति। धातुभ्यः एव धातोः एव भवन्ति तिङ् प्रत्ययाः। वयं जानीमः यदा भूति इति भवति इति रूपं भवति, करोति इति करोति इति रूपं भवति, एतत् सर्वं तिङ् प्रत्ययः भवति। तिङ् प्रत्ययान् विहाय अन्ये ये प्रत्ययाः भवन्ति तेषां नाम कृत् प्रत्ययाः इति। तर्हि एतत् संज्ञाविधायकं सूत्रम् इति। कृत् इति अनेन सूत्रेण कृत् इति संज्ञा नामकरणं भवति। अर्थात् एतेषां प्रत्ययानां, केषां प्रत्ययानां? यदा कर्तव्यं, करणीयम्, एतत् सर्वं किमर्थं वयं कृत् प्रत्ययान्त कृतन्त शब्दः इति वदामः इत्युक्ते कृततिङ् इति सूत्रेण आचार्येण तत्र संज्ञा कृता अस्ति। एतेन कारणेन तत्र तदेतत् सूत्रम् अत्यन्तं महत्त्वपूर्णं। तदस्माभिः ज्ञातव्यं, मनसि स्थातव्यं भवति। कृत् कृत् अतिङ् इति द्विपदं सूत्रं। तत्र काशिकायां किञ्चित् दीर्घं विवरणम् अस्ति। अस्मिन् धात्वधिकारे तिङ् वर्जितः प्रत्ययः कृत् संज्ञकः भवति इति अस्ति। मनोरमा सिद्धान्तकौमुद्यां तु सन्निहिते धात्वधिकारे तिङ् भिन्नः प्रत्ययः कृत् संज्ञः स्यात् इति तत्र किञ्चित् शार्ट् मध्ये सिद्धान्तकौमुदीकारः वदति। तर्हि सन्निहिते धात्वधिकारे तिङ् भिन्नः प्रत्ययः कृत् संज्ञः स्यात्। तर्हि कृत् संज्ञा विधायकं सूत्रम् एतदस्ति। एतत् ज्ञात्वा वयं पुनः तत्र धातोः इति सूत्रं वयं दृष्टवन्तः। एतत् सूत्रम् इदानीं तर्हि तत्र तावदेव इदानीम् अस्मिन् विषये वक्तव्यम्। अर्थात् अधिकारसूत्रम् अग्रे अग्रे एतस्मात् अग्रे ये प्रत्ययाः भवन्ति ते सर्वे प्रत्ययाः धातोः भवति इति एतस्य अधिकारः। तर्हि अग्रे अग्रे यः कोऽपि वा प्रत्ययविधायकं सूत्रं भवति तत्र सर्वत्र धातोः इति भवति। अर्थात् सर्वसूत्राणाम् अर्थे धातोः इति भवति। तद् अस्माकं मनसि सर्वदा भवितव्यं। कुतः भवति इति प्रश्नः पुनः न उत्पद्यते इत्यर्थः। तर्हि तदनन्तरम् इदानीम् अत्र प्रत्ययविधायकसूत्राणां पूर्वं तत्र केचन नियमाः भवन्ति। केचन नियमाः तत्र उच्यन्ते। तत्र कृदन्तप्रकरणस्य कृत् प्रत्यय विधायक सूत्राणां एक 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 महत्वपूर्ण नियमः अस्ति तत्र। तद् इदानीम् अग्रिमसूत्रेण प्रतिपाद्यते। तत्र एवमस्ति। अग्रिमं तत्र सूत्रं भवतां पुस्तके दृश्यते। वासरूपो अस्त्रियाम् इति सूत्रं तत्र दृश्यते। तत्र अग्रिमं सूत्रम् भवतां टेक्स्ट मध्ये पश्यतु। वा असरूपो अस्त्रियाम् इति सूत्रमस्ति। एकनिमेषः। जानामि एतत् कार्यं न करोति सम्यक्। अग्रिमं सूत्रं पश्यामः। भवतां टेक्स्ट मध्ये दृश्येत। अत्र दर्शयामि अहं। वा असरूपः अस्त्रियाम् इति तत्र त्रिपदं सूत्रं। वा असरूपः अस्त्रियाम् इति तत्र त्रिपदं सूत्रं।
तत्र एवमस्ति, तत्र उपपदं सप्तमीस्थम् इति तत्र पूर्वमस्ति 3192, तस्य अनुवृत्तिः भवति तत्र इति अनुवर्तते। तदनन्तरं कृततिङ् इति सूत्रमस्ति, कृततिङ् इति सूत्रात् कृत् इति अनुवर्तते। तर्हि तत्र अनुवृत्तिद्वयं, तत्र उपपदं सप्तमीस्थम् इति सूत्रात् तत्र इति अनुवर्तते, कृततिङ् इति सूत्रात् कृत् इति अनुवर्तते। एक विशेष नियमः भवतः, अहम् एतस्य सूत्रस्य विवरणात् पूर्वं किञ्चित् सामान्य विवरणं करिष्यामि। वयं जानीमः, अहं गतदिनद्वये उक्तवान्, व्याकरणशास्त्रस्य विवरणसम्प्रदायः नाम सामान्यनियमान् अपि वदति, तदनन्तरम् अपवादनियमान् अपि प्रतिपादयति। एतद् अहं पूर्वम् उक्तवान्। सामान्यनियमानां शास्त्रे उत्सर्गः इति उच्यते। तत्र नाम अस्ति, किमस्ति? उत्सर्गः इति उच्यते। नाम उत्सर्गः इति वदति। तत्र उत्सर्गः इति नाम भवति। उत्सर्गः इत्युक्ते तस्य आशयः किं भवति? तत्र सामान्यः इत्यर्थः। उत्सर्गः इति उच्यते। उत्सर्गः इत्युक्ते सामान्यः इत्यर्थः इति एक नियमः। तदनन्तरं पुनः अपरसूत्राणि भवन्ति, अपवादः इति उच्यते। तर्हि उत्सर्गनियमेन अपवादनियमेन, सामान्यनियमेन तदनन्तरं पुनः अपवादनियमेन च शास्त्रं प्रवर्तते। कारणम् एकैकं रूपं स्वीकृत्य प्रतिपादनम् इति तु न भवति। यदा रामः इति एकं रूपं स्वीकुर्मः, तदनन्तरं तस्य प्रक्रिया, तदनन्तरं पुनः कृष्णः इति रूपं स्वीकुर्मः, तदनन्तरं पुनः देवः इति रूपं स्वीकुर्मः, तथा वृक्षः तन्न भवति। तर्हि सर्व अकारान्तानाम् एवं भवति। तत्र कुत्रचित् भेदः भवति चेत् एवम् अपवादनियमः भवति इति व्याकरणशास्त्रस्य सम्प्रदायः एषः। भवन्तः जानन्ति, तदेव तत्र महाभाष्ये अस्ति खलु, यदा बृहस्पतिरिन्द्राय दिव्यं वर्षसहस्रं शब्दान् प्रोवाच इति वदति, तदपि न अन्तं जगाम, कारणं तदहं पूर्वम् उक्तवान् आसम्। तर्हि अत्र नियमः एवं भवति, उत्सर्गनियमाः अपि भवन्ति, अपवादनियमाः अपि भवन्ति। तदाधारेण शास्त्रं भवति। उत्सर्ग इत्युक्ते, उत्सर्गशब्दस्य वस्तुतः कः अर्थः? उत्सर्ग इत्युक्ते, उत्सर्गस्य अर्थः तु सामान्य इति अर्थः। उत्सर्गः नाम सामान्यः। तत्र परन्तु शास्त्रे उत्सर्गः इति उच्यते। शास्त्रे तु उत्सर्गः इति उच्यते, परन्तु तस्य आशयः सामान्यः इति। तर्हि सामान्य अपवाद इति द्विधा प्रवर्तते। वयं जानीमः, अन्यत्र सर्वत्र यदा वयं पश्यामः, तर्हि उत्सर्गस्य यदि स्थाने यदि अपवादनियमः भवति चेत् अपवादनियमः एव प्रवर्तते। अपवादनियमः एव प्रवर्तते, उत्सर्गस्य प्रवृत्तिः न भवति। यदा सामान्येन अपवादेन उत्सर्गः बाधते, तत्र बाधा भवति। बाधा इति उच्यते। तत्र एक टेक्निकल टर्म् अस्ति व्याकरणे, वयं किं वदामः? बाधा इति भवति। बाधते, सामान्यस्य बाधा भवति अपवादेन, इत्युक्ते तत्र एकमेव रूपं भवति। अर्थात् अपवाद यदा वयं जानीमः, यदा किमस्ति, आद्गुणः इति सूत्रमस्ति। अवर्णाद् अचि परे एकः गुणः स्यात् इति अस्ति। अवर्णाद् अचि परे एकः गुणः स्यात् इति, अवर्णात् अचि परे इति आद्गुणः इति अस्ति। तत्र पश्यतु, वृद्धिरेचि इत्यपि सूत्रमस्ति। वृद्धिरेचि इत्यपि सूत्रमस्ति। तर्हि एजादौ परे वृद्धिः भवति इति अस्ति। तर्हि अचि इत्यत्र गुणः, परन्तु एच् परे पुनः किं भवति? वृद्धि भवति। तर्हि तत्र अपवादः नियमः। तर्हि प्रथमम् अच् परे गुणः इति उक्तं, तदनन्तरम् एच् परे वृद्धिः भवति। तर्हि पुनः वृद्धिरेव भवति, अपवादनियमः भवति। सर्वत्र यदि उत्सर्गः अपवादः भवति चेत् अपवाद एव भवति, उत्सर्गः न भवति इति व्याकरणशास्त्रस्य सामान्यनियमः। यत्र यत्र तथा भवति, यत्र यत्र सामान्यस्य स्थाने उत्सर्गविधिः भवति, तर्हि तत्र सामान्येन अपवादेन उत्सर्गस्य बाधा भवति इति आशयः। अपवादेन सामान्यस्य बाधा भवति। सामान्य इत्युक्ते उत्सर्गः इति बाधा भवति इति व्याकरणस्य नियमः। परन्तु अस्मिन् प्रकरणे तथा नास्ति।
अस्मिन् प्रकरणे किञ्चित् भेदः अस्ति। तद् भेदं प्रतिपादयितुमेव एतस्य सूत्रस्य आरम्भः। कस्य सूत्रस्य आरम्भः? वा असरूपो अस्त्रियाम् इति सूत्रस्य आरम्भः। एतस्य सूत्रस्य असरूपः इति शब्दः अस्ति। समानं रूपं यस्य सः इति स्वरूपः। समानं रूपं यस्य सः इति स्वरूपः। न स्वरूपः असरूपः इति तस्य विग्रहम्। समानं रूपं यस्य सः स्वरूपः, न स्वरूपम् असरूपम् असरूपः। तत्र विग्रहवाक्यं पश्यामः। अस्त्रियाम् इति अस्ति, तत्र अपरः शब्दः अस्त्रियाम् इति शब्दः। अस्त्रियाम् इत्युक्ते किमस्ति? न स्त्री अस्ति, न स्त्री अस्ति, तस्याम् अस्त्रियाम् अस्त्रियाम् इति तस्य विग्रहवाक्यं। तत्र अस्त्रियाम् इत्युक्ते तत्र एवमस्ति, अत्र यः नियमः, एतस्मिन् सूत्रे यः नियमः प्रतिपाद्यते सः नियमः स्त्री अधिकारे न भवति। अत्र स्त्री प्रत्ययाः भवन्ति, स्त्री अधिकार प्रत्ययाः भवन्ति, तान् विहाय भवन्ति। अर्थात् तत्र एतस्य प्रवृत्तिः नास्ति। असरूपः इत्युक्ते अहम् उक्तवान् न समानं रूपम्। तर्हि धात्वधिकारे अस्मिन् प्रकरणे एतत् वैशिष्ट्यमस्ति। तत्र अपवादेन उत्सर्गस्य बाधा न भवति। अत्र विकल्पेन बाधा भवति, विकल्पेन बाध्यते। अर्थात् पूर्णरूपेण नित्यबाधा नास्ति। अन्यत्र सर्वत्र किं भवति? अपवाद नियमेन सामान्य नियमस्य नित्यं बाधा भवति। परन्तु अस्मिन् प्रकरणे कृत् प्रकरणे वैशिष्ट्यं नाम, कृत् प्रकरणस्य वैशिष्ट्यं नाम किमस्ति? अत्र अस्मिन् धात्वधिकारे, धात्वधिकारः द्विधा, इतः पूर्वमपि एकः धात्वधिकारः आगतः अस्ति, तत्र नास्ति। अस्मिन् धात्वधिकारे असरूपः अपवाद प्रत्ययः उत्सर्गस्य बाधकः वा स्यात् विकल्पेन भवति इत्यर्थः। इत्युक्ते पुनरपि एकवारं सूत्रार्थं पश्यामः। किमस्ति? अस्मिन् धात्वधिकारे, यदा अस्मिन् धात्वधिकारे इत्युक्ते इदानीं यदुक्तम् अस्माभिः, अर्थात् धातोः इत्यारभ्य कियत्पर्यन्तम्? आतृतीय समाप्तेः इति। अस्मिन् धात्वधिकारे इत्युक्ते तृतीय अध्यायस्य अन्तिमसूत्रपर्यन्तम् इति। असरूपः प्रत्ययः। पश्यतु, कुत्रचित् प्रत्ययेषु समानरूपता भवति। प्रत्ययाः कुत्रचित् समानरूपाः भवन्ति, तत्र अयं नियमः न प्रवर्तते। यदा उदाहरणाय अहं वदामि, कदाचित् अहं किञ्चित् प्रश्नान् पृच्छामि चेत् भवन्तः यदि किञ्चित् प्रतिक्रियां कुर्वन्ति तर्हि ममापि उत्साहः वर्धते। किञ्चित् मैक् भवन्तः कुत्रचित्, यदि यशां समीपं गृहे बहु कोलाहलः नास्ति, ते कृपया मैक् किञ्चित् ऑन् करोति चेत् व्याकरणे किञ्चित् एकं कम्युनिकेशन् भवति चेत् इतोपि उत्साहः भवति। एकः प्रत्ययः अत्र उल्लिखितः अस्ति। कः प्रत्ययः एषः? यत् प्रत्ययः। इदानीम् अपरः कश्चन प्रत्ययः उल्लिखितः अस्ति। तत्र इतोपि एकं प्रत्ययं तत्र दर्शयामि। तत्र किं भवति पश्यतु, तत्र किमस्ति? इदानीं कश्चन अपरः प्रत्ययः ण्यत् प्रत्ययः। पश्यतु, अत्र ण्यत् प्रत्ययः भवति। पश्यतु, भवन्तः वदन्ति यदा स्वरूपता इति विषयः अस्ति। अहम् उक्तवान् समानं रूपं प्रत्ययानां भवति चेत् इति उक्तवान्। समान प्रत्ययाः, अत्र वयम् अस्माकं पुरतः प्रत्ययत्रयमस्ति। तर्हि भवन्तः वदन्तु, तत्र एते प्रत्ययाः समान प्रत्ययः वा अथवा भिन्न भिन्न प्रत्ययाः भवति वा इति। यत् इति एकः प्रत्ययः, स्वरूपता इत्युक्ते समानं रूपं,
यदा परन्तु अत्र समानरूपता तु न दृश्यते न। अत्र यत् इति एकः प्रत्ययः अस्ति, अपरः प्रत्ययः क्यप् इति प्रत्ययः अस्ति, एकः प्रत्ययः ण्यत् इति प्रत्ययः भवति। तर्हि समानरूपता इति प्रत्यक्षतया न दृश्यते। सत्यं? समानरूपता इति प्रत्यक्षतया न दृश्यते, प्रत्ययत्रयं दृश्यते। परन्तु अस्मिन् शास्त्रे यदा समानरूपप्रत्ययः कथम् इति पश्यतु। यदा अत्र अनुबन्धलोपः भवति, सर्वत्र अनुबन्धलोपः भवति। अनुबन्धलोपः भवति चेत् कथं भवति इति पश्यामः वयं। यदा प्रथमः प्रत्ययः तत्र तकारः इत् भवति, अवशिष्यते किम्? रैट् रैट् गुड्। क्यप् इति प्रत्ययः, क्यप् इति प्रत्यये भवन्तः वदन्तु अनुबन्धलोपः भवति चेत् किम् अवशिष्यते? य। सत्यम्? अग्रे वयं गच्छामः। ण्यत् इति प्रत्ययः भवति, ण्यत् इति प्रत्यये किम् अवशिष्यते? य एव अवशिष्यते। तर्हि एतत् द्रष्टव्यं भवति। अस्माकम् अनुबन्धलोपानन्तरं यद् अवशिष्यते तत्र सरूपता अस्ति वा इति द्रष्टव्यम्। इदानीं सरूपः अस्ति वा? समानं रूपम् अस्ति वा? समानं रूपमस्ति। सर्वे एते प्रत्ययाः सरूपाः। इदानीं पश्यतु भवन्तः, अन्यत्र पश्यामः वयं। यदा इदानीं पश्यतु, यत् इति प्रत्ययः, अपरः प्रत्ययः अस्ति, तत्र अपरम् एकं प्रत्ययं कृतवान्, तव्यत् इति प्रत्ययः। पश्यतु, अत्र सरूपता अस्ति वा इति वयं पश्यामः। अत्र अनुबन्धलोपानन्तरं किं भवति? य भवति। अत्र अत्र अपरत्र किं भवति? अनुबन्धलोपानन्तरं किं भवति? तव्यं। रैट्? अत्र पश्यतु, अत्र असरूपता अस्ति, अत्र सरूपता नास्ति। उपरि किमस्ति? सरूपता अस्ति। अर्थात् यत् क्यप् ण्यत् दृष्ट्वा भिन्नं भिन्नम् इव दृश्यते, असरूप इव दृश्यते। परन्तु अस्मिन् शास्त्रे सरूपतायाः निर्णयः कदा भवति? इत्संज्ञकवर्णानां लोपानन्तरं द्रष्टव्यम्। इत्संज्ञकवर्णसहितं न द्रष्टव्यम्। इत्संज्ञकवर्णलोपानन्तरं सरूपता अस्ति वा इति, उत्सर्गप्रत्ययस्य अपवादप्रत्ययस्य। पश्यतु, अत्र यत् प्रत्ययः भवतु, तदनन्तरं तस्य अपवादरूपेण क्यप् प्रत्ययः भवति इति चिन्तयतु। परन्तु सरूपमस्ति। तर्हि अत्र अस्मिन् शास्त्रे किमुक्तम् इति अहं वदामि इदानीं। यत्र सरूपप्रत्ययाः भवन्ति, पायिण्ट् द्वयं नोट् करणीयं। यत्र सरूपप्रत्ययाः भवन्ति तत्र अपवादः उत्सर्गस्य किं भवति? नित्यं बाधकः भवति। यत्र किं भवति चेत् सरूपता भवति चेत्, यदा अत्र पश्यतु, यत् स्थाने क्यप् भवति तर्हि एकमेव रूपं भवति, क्यप्। किमर्थम्? अत्र सरूपता अस्ति। यत्र सरूपता नास्ति, असरूपता अस्ति, अर्थात् य तव्य इति द्वयम्। असरूपता भवति तर्हि उत्सर्गेणापि रूपं भवति, अपवादस्यापि रूपं भवति। इत्युक्ते रूपद्वयं भवति, वैकल्पिकं रूपं भवति। अर्थात् उत्सर्गस्यापि रूपं भवति, विकल्पेन बाधते इति तस्य आशयः। यत्र सरूपता भवति तत्र नित्यबाधा, यत्र असरूपता भवति तत्र विकल्पेन बाधा भवति। यदा उदाहरणाय एतत् असरूपम्, अर्थात् य तव्य इति असरूपं, परन्तु पूर्वमुक्तं तत्तु वस्तुतः किमस्ति? तत्तु स्वरूपमस्ति। तत्स्वरूपं यत्र भवति तत्र अपवादेन सामान्यस्य नित्यबाधा इति। अत्र प्रथमपङ्क्तौ वयं पश्यामः। अत्र वयं पश्यामः चेत् यदा प्रथमं मया उदाहरणानि दत्तानि सन्ति तत्र किं भवति? नित्यं किं भवति? बाधते। तत्र नित्यं बाधते इति भवति। तत्र नित्यबाधा भवति अत्र प्रथमं। परन्तु यदा वयम् अत्र आगच्छामः, यत्र असरूपता भवति तत्र तु किं भवति? तत्र विकल्पेन
बाधते इति भवति। पश्यतु, इति नियमः। अर्थात् यत्र भिन्न भिन्नं भवति तत्र एकः अपवादप्रत्ययस्यापि रूपं भवति, तत्र किं भवति, सामान्यप्रत्ययस्यापि रूपं भवति। परन्तु यत्र स्वरूपता भवति तत्र तु नित्यबाधा भवति, एकमेव रूपं भवति इति एतस्य सामान्यं विवरणं। सामान्यं विवरणं, सूत्रविवरणं समाप्तं नास्ति। अहम् उदाहरणेन एतस्य पुनः श्वः भवताम् अत्र उदाहरणेन अहं पुनः दर्शयामि कथं तस्य रूपाणि भवन्ति इति। तदनन्तरं वयम् अग्रे गच्छामः। एतत् बेसिक् प्रिन्सिपल् अस्ति कृदन्तप्रकरणस्य। तेन कारणेन एतस्य विवरणं किञ्चित् दीर्घं भवति, परन्तु भवन्तः अद्य किञ्चित् एवं चिन्तयतु। भवतां हस्ते सिद्धान्तकौमुदी अस्ति, भवन्तः किञ्चित् अग्रे अपि पश्यतु। तर्हि यदा प्रथमपङ्क्ति यत् केप् ण्यत् इत्यत्र अनुबन्धलोपानन्तरं य इति अवशिष्यते, तेन कारणेन स्वरूपप्रत्ययः तत्र नित्यम् अपवादसूत्रेण सामान्यसूत्रस्य बाधा। यत् तव्यत् इति भिन्नं भिन्नम् असरूपः भवति, तत्र अपवादप्रत्ययेन सामान्यप्रत्ययस्य विकल्पेन बाधा भवति। इत्युक्ते तत्र सामान्यप्रत्ययेनापि रूपं भवति, अपवादप्रत्ययेनापि रूपं भवति इति रूपद्वयं भवति इति विकल्पः इति उच्यते। इति अद्यतनविषयः।